श्रीगणेशाय नमः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद राम मगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वानरिणवत्स समरे विजयस्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम्। जयावहं जपं नित्यमक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम्। चिन्ताशोकप्रशमन मायुर्वर्धनमुत्ततम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम्। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्माश्च विष्णुश्च शिवस्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः। वायुर्महिम्न प्रजाः प्राणऋतुकर्ता प्रभाकरः। आदित्यसविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भो स्त्वष्टा मार्तण्डकोशुमान्। हिरण्यगर्भः शिशिर स्तपनो हस्करो रविः। अग्निगर्भोदितिपुत्रः शपशिशिरनाशनः। व्योमनाथस्तमोभेदी ऋग्यजूसामपारगः। घनरुष्टिरपां मित्रो विन्द्यविधिप्लवङ्गम्। आतपी मण्डली मृत्युः पिङ्गला सर्वतापनः। कविर्विश्वो महातेजा रक्तसर्वभवद्भवः। नक्षत्रग्रहताराणा मदिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रे नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सूराय आदित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हेमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामी कराभाय हरये विश्वकर्मणे। नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयेतेष वे भूतं तमेष सृजति प्रभुः। पायतेष तपत्येष वर्षतेष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसदति राघव। पूजयस्वेन मेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जपत्वा युद्धेषु विजयिष्यति। अस्मिन् क्षणे महाबाहो रावणं त्वं जियष्यसि। एवमुक्त्वा ततोऽगस्त्यो जगामस्यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परमहर्षं वाप्तवान्। तीराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतः। सर्वयत्नेन महता ऋतस्तस्य वधे भवत्। अथ रविरवद निरीक्ष्य। राममुदितमनः परमं प्रश्यमानः निशिचरपतिसंशय विदित्वा सुरगणा मध्यगतो वचस्वरेति। इति वाल्मीकिरामायणे अगस्त्यप्रोक्तम् आदित्यहृदयस्तोत्रं सम्पूर्णम्। श्री स्वामी समर्थ।